ब्रह्मशब्दस्य हि व्युत्पाद्यमानस्य नित्यशुद्धत्वादयः अर्थाः प्रतीयन्ते बृहतेर्धातोरर्थानुगमात्। मया ह्यः एव उक्तं बहुषु ग्रन्थेषु बृहतेर्धातोरर्थानुगमात् दृश्यते, परन्तु तद् अप्रामाणिकम् इति वदन्ति। बृंहतेः इति अपेक्षते, यतः अयं धातुनिर्देशः धातुद्वयमस्ति। ब्रीहि वृद्धौ इति धातुः, बृह वृद्धौ इति धातुः, अर्थः समानः, परन्तु ब्रह्म इति शब्दः निष्पादनीयश्चेत् ब्रीहि धातोः ग्रहणम् अपेक्षते। ब्रीहि धातोः निर्देश एव, तस्मात् ब्रीहि धातोरेव अयं निर्देशः इति वक्तव्यम्। इक्स्तिपौ धातुनिर्देशे इति सूत्रोक्तरीत्या धातोः निर्देशः अयं बृंहतेः इति। ब्रीहि धातुश्चेत् तस्य बृंहति बृंहतः बृंहन्ति इति रूपाणि, बृंहति बृंहतः बृंहन्ति इति। तर्हि बृंहतेः इति निर्देशो भवति, स्तिपानिर्देशः। बृहवृद्धौ इति धातुश्चेत् बर्हति बर्हतः इत्येवं रूपाणि भवन्ति, तर्हि एवं धातुनिर्देशो न भवति। अपि च इदं ब्रीहि धातुश्चेत् मया किञ्चित् वक्तुम् आरब्धं ह्यः। इदित् भवति, इदित् तदा नुमागमः, इदितो नुम् धातोः इति नुमागमः भवति, नकारागमः, तस्य पुनः अकारादेशः, एवं क्रमेण निष्पादनीयः भवति ब्रह्मशब्दः। मनिन् प्रत्ययः। एवञ्च किं जातं नाम एतत् बहुमया नोच्यते तत्र बृंहतेर्धातोरर्थानुगमात् इत्येव पाठः अपेक्षते। मनिन् प्रत्ययः, ब्रीहि वृद्धौ इति धातोः मनिन् प्रत्ययः। मनिन् प्रत्ययो नाम मन् इत्येव भवति। नकारः हलन्त्यमिति इकारोपि उच्चारणार्थः मन इत्येव, ब्रीहि मन् इत्येव स्थितिः। इदानीं नुमागमः कर्तव्यः मध्ये। मध्ये इत्युक्ते मध्ये इति न, मध्ये एव भवति, बृहि इति खलु, बृहधातुः। बृहि इत्यपि इकारोपि नापेक्षते, इदानीम् उच्चारणार्थत्वेन गतः, बृह् इति भवति। बृह् इत्यत्र नुमागमः भवति। आगमः इति कृत्वा कस्यचित् स्थाने इति न, इदमस्ति किल मिदजोन्त्यात् परः इति, अन्त्याद् अचः परः भवत्ययम्। अत्र अन्त्यः अच्, ऋकारः, बकारोत्र ऋकारः, ऋकाराद् अनन्तरम् अयं भवति, न इति भवति। बृन्ह मन् इति भवति। अनन्तरं मनिन् प्रत्ययः तु सर्वेभ्यः औणादिकसूत्रेण सर्वेभ्यो धातुभ्यो विहितः। अनन्तरं विशिष्य बृंहतेर्धातोरेव यः नुमागमः, तस्य आकारादेश विधायकं सूत्रं मया विस्मृतं, किमपि सूत्रमस्ति बृंहतेः इति, किञ्चित् च इति आगच्छति। तेन सूत्रेण तस्य नकारस्य अकारादेशो भवति। एवं क्रमेण जायते रूपं। अकारे स्थिते पुनः इको एणचि इति बृ इत्यस्य ब्रा इति रेफः भवति। एवञ्च निष्पत्तिकाले ब्रह्म इति निष्पद्यते। ब्रह्मन् इति नकारलोपे ब्रह्म इति निष्पद्यते। उच्चारणं तु ब्रह्म इति भवति। तद् शिक्षा वर्तते, तदर्थं शिक्षाग्रन्थानुसारेण वैपरीत्यं भवति। पदस्य निष्पत्तिकाले लेखनमपि तथैव खलु क्रियते, ब्रह्म ब्रह्म इत्येव। ब्रह्मः मुह इति मकारः पूर्वम् आगच्छति। अस्तु, इत्येवम् एवं रूपेण व्युत्पाद्यमानस्य ब्रह्मशब्दस्य मत्वर्थे बृहत्ववत्
तत्त्वर्थे वा बृहत् स्वार्थे वा स्वार्थे स्याद् वा धर्मी निर्दिश्यते खलु तत्त्वर्थे एव भवति एवञ्च यद्यपि अत्र धर्मधर्मिभावो नास्ति तदन्यत् तत् अर्थपर्यालोचनया शब्दनिष्पत्तिकाले तथैव एवं न बृहत् इत्युक्ते धर्मी खलु निर्दिश्यते बृहत् इत्युक्ते धर्मी निर्दिश्यते बृहत्त्वविशिष्टम् इत्येव शब्दात् लभ्यते इति कृत्वा तस्मिन्नेव अर्थे शब्दस्य प्रयोगः इति तु निर्धर्मकेऽपि वस्तूनि प्रयोक्तुं शक्यते एतदनुसारेण गोशब्दः वर्तते खलु गच्छति इति गौः इत्येव शब्दस्य निष्पत्तिः परन्तु तिष्ठन्त्यामपि गवि गोशब्दप्रयोगः अस्ति गच्छति मनुष्ये गोशब्दप्रयोगः नास्ति पृथिव्यां तत् भिन्ना शक्तिः तत्र भिन्ना शक्तिः पृथिव्याम् अस्ति सत्यं तदपि योजनीयमस्ति सर्वत्रापि गोशब्दस्य निष्पत्तिः कथम् इति पृष्टे गच्छति इति गौः गमुधातोरेव प्रवृत्तिनिमित्तम् अन्यत् व्युत्पत्तिनिमित्तम् अन्यत् व्युत्पत्तिकाले कश्चिदर्थः लभ्यते तमर्थमादायैव शब्दस्य प्रवृत्तिः इति वक्तुं न शक्यते कुत्रचित् तथा भवत्यपि तदा एव खलु यौगिकशब्दः इत्युच्यते व्युत्पत्तिकाले यैः अवयवैः शब्दः निष्पद्यते तम् अवयवार्थमादायैव शब्दः प्रवर्तते चेत् प्रवृत्तिनिमित्तं व्युत्पत्तिनिमित्तं च एकम् इदानीं ब्रह्मशब्दस्य प्रवृत्तिनिमित्तम् आदाय इत्युक्ते अवयवशक्तिमादाय अपि प्रयोगः कर्तुं शक्यते रूढिमादाय अपि प्रयोगः कर्तुं शक्यते प्रयोगश्च अस्ति प्रकृते मया ह्यः उक्तन्यायानुसारेण रूढ्यर्थेषु विनिगमनाविरहे यौगिकार्थः स्वीक्रियते उपपदं किमपि नास्ति ब्रह्म इति उच्यते तद् निरतिशयबृहत्वविशिष्टम् इति तर्हि उपपदसङ्कोचकं किमपि नास्ति तर्हि निरतिशयं बृहत्वं योगः समुन्मिषति रूढिषु रूढ्यर्थेषु विनिगमनाविरहे योगः समुन्मिषति इति किमर्थं वक्तव्यम् अन्यथा रूढिः योगम् अपहरति इति न्यायः वर्तते रूढिर्बलीयसी सत्यं रूढिर्बलीयसी एव परन्तु रूढ्या कः अर्थो ग्राह्यः अयमेव अर्थः इति निर्णयः अस्ति चेत् अवश्यं बलीयसी भवति परन्तु यदि निर्णायकं किमपि नास्ति तदानीं योगस्यैव आश्रयणं कर्तव्यं कल्प्यमन्यत् सिद्ध्यति अयमेव न्यायः एकस्यैव न्यायस्य अनेकैः शब्दैः वर्णनं क्रियते एवं क्लुप्तेषु विनिगमनाविरहे कल्प्यमन्यत् सिद्ध्यति तस्मात् निरतिशयं बृहत्वं निरतिशयबृहत्ववत् किञ्चित् वस्तु अत्र ब्रह्मशब्देन निर्दिश्यते इति किमपि प्रमाणम् अपर्यालोच्यापि लभ्यते इति विशेषः लभ्यते नाम न निर्णीयते निर्णेतुं न शक्यते परन्तु एवमेव स्यात् इति सम्भावना तु भवति तस्मात् शिवः विष्णुः इति किमपि देवताविशेषः अत्र विशिष्य उच्यते इति कथनमपि अयुक्तमेव न तत्र नियामकं किमपि नास्ति विष्णुरूपमेव ब्रह्म सगुणं ब्रह्म इति वर्तते सगुणस्य ब्रह्मणः अपि सगुणं रूपम् इदमेव रूपं ग्राह्यम् इत्यत्र किं नियामकमस्ति सगुणं रूपम् अस्माभिः पुराणादिप्रसिद्ध्यनुसारेण आराध्यमानानि परमेश्वरस्य अनेकानि रूपाणि सन्ति तेषु मध्ये एतादृशमेव रूपं ग्राह्यम् इत्यत्र किमपि नियामकमस्ति वा तथा नास्ति तत्र विष्णोः यादृशं रूपं पुराणेषु वर्ण्यते तादृशं रूपं किम् उपनिषत्सु कुत्रचित् उक्तं वा नास्ति सूत्रकारेणापि अग्रिमसूत्रानुसारेण सूत्रे यदुक्तं तत् जगज्जन्माद्यस्य यतः इत्यस्ति तर्हि चतुर्मुखब्रह्मा ग्राह्यः इत्येव स्यात् पुराणप्रसिद्ध्यनुसारेण सृष्टिकर्ता स एव इति वर्तते
भौतिकानां सृष्टेः कर्ता स एव इति वर्तते, तस्यैव ग्रहणं स्यात् इत्येव आशङ्क्य दीक्षितेन्द्रैः किं कृतं, तस्य व्यावृत्त्यर्थं सूत्रस्य अन्यापि योजना सम्भवति इत्युक्तं। कस्य? जन्माद्यस्य यतः इति सूत्रस्य। आद्यस्य जन्म यतः ततो इति। आद्यशब्देन चतुर्मुखः स्वीक्रियते, तस्यापि जन्म यस्मात् भवति तत् परमात्मा इति सूत्र। अन्यापि सूत्रयोजना भवतु, एकस्य सूत्रस्य अनेका योजना सह्यते इति इयमपि योजना तैः स्वीकृता। आद्यस्य हिरण्यगर्भादेः जन्म यस्मात् भवति, जन्मादि यस्य इति न, जन्म आद्यस्य इत्यपि योजना। अस्तु, एवञ्च परमात्मा गृह्यते इत्येव, सः निर्गुणः शास्त्रेण प्रतिपादितः, सगुणोऽपि प्रतिपादितः। सर्वथापि निरतिशयबृहत्वम् अस्ति। नित्यशुद्धबुद्धमुक्तत्वादयः अत एव अर्थात् प्रतीयन्ते इति। नित्यशुद्ध अयं शब्दः भाष्ये सर्वत्र आगच्छति। नित्यशुद्धबुद्धमुक्तं मुक्तस्वभावं ब्रह्म जगत्कारणम् अस्मिन् शास्त्रे प्रतिपाद्यते, सर्वत्र आगच्छति। नित्यशुद्धम् इत्यनेन निर्धर्मकत्वम् उच्यते। नित्यबुद्धं, नित्य इति सर्वत्र योजनीयं। नित्यबुद्धत्वं स्वप्रकाशत्वं, बुद्धस्वभावः इत्युक्ते तत् अप्रकाशमानं न तिष्ठति इत्यर्थः। अप्रकाशमानं नैव तिष्ठति इत्यस्य अभिप्रायकः स्वप्रकाशम् इत्यर्थः। एवञ्च नित्यबुद्धस्वभावं नाम स्वप्रकाशं। नित्यशुद्धबुद्धमुक्तं, मुक्तं नाम स्वतन्त्रम्, अन्यनिरपेक्षस्थितिकम्, अन्यनिरपेक्षस्थितिकम् इत्यर्थो लभ्यते। एवं विधं ब्रह्म मुक्तप्राप्यं ब्रह्म, मुक्तस्य स्वभावः अयमेव। एतादृशं ब्रह्म प्रतिपाद्यते। धात्वर्थपर्यालोचनया एव अयमर्थः प्रतीयते इत्येव उक्तं, न निर्णीयते। एते अर्थाः प्रतीयन्ते इत्येव भाष्यकारैरुक्तं। निर्णयो न भवति, निर्णयस्तु प्रमाणादिपर्यालोचनया कर्तव्यः। अन्यः कोऽपि अर्थो न प्रतीयते इति तात्पर्यं। न प्रतीयते च किञ्चित् देवताविशेषः उच्यते इति प्रतीतिरेव न भवति। जीवेषु मध्ये कश्चित् उच्यते इत्यपि प्रतीतिर्न भवति। ब्रह्मतेर्धातोरर्थानुगमात् सर्वस्य आत्म एवञ्च किं जातं, किमर्थमिदम् इयं पङ्क्तिरारब्धा इत्युक्ते ब्रह्म अप्रसिद्धं न, शब्दादेव तस्य स्वरूपं किञ्चित् प्रतीयते। अयं तु शब्दः लोकप्रसिद्धः। सर्वस्य आत्मत्वाच्च ब्रह्मास्तित्वप्रसिद्धिः। ब्रह्म इति अयमात्मा ब्रह्म इत्यादि श्रुत्या आत्मैव ब्रह्म, आत्मनः एव वास्तविकं रूपं ब्रह्मशब्देन निर्दिश्यते इति उपनिषद्वाक्यानाम् आपाततः पर्यालोचनयापि लभ्यते। निरूपणात् प्रागपि लभ्यते। अयमात्मा ब्रह्म इत्यादिना। आत्मा च प्रसिद्धः। आत्मनः प्रसिद्धत्वादेव तदभिन्नस्य ब्रह्मणोपि आत्मत्वेन प्रसिद्धिर्भवति। ब्रह्मणोपि आत्मा च प्रसिद्धः खलु लोके। आत्मा अहम् इति प्रसिद्धः। आत्मा यद्यपि शुद्धरूपेण न प्रसिद्धः, परन्तु कर्तृत्वादिविशिष्टरूपेण तु आत्मा प्रसिद्धः। स तु शरीराद्यतिरिक्तत्वेन वा ब्रह्मभिन्नत्वेन वा लोके न प्रसिद्धः स्यात्। ब्रह्माभिन्नत्वेन लोके न प्रसिद्धः स्यात्। ब्रह्माभिन्नत्वेन श्रुतौ वस्तुगत्या उच्यते। तदस्माभिर्न ज्ञायते चेत् न ज्ञायताम्। आपाततोपि न ज्ञायते चेदपि न ज्ञायताम्। तथापि लोके आत्मा प्रसिद्धः खलु। मया ब्रह्माभिन्नत्वेन प्रसिद्धिर्वर्तते इति मम नापेक्ष्यते। सः निर्णयात् परमेव भवतु, तात्पर्यपर्यालोचना अनन्तरमेव भवतु। ततः प्रागपि आत्मा प्रसिद्धो वा न वा, आत्मा प्रसिद्धः। ब्रह्माभिन्नत्वेन न प्रसिद्धश्चेदपि मास्तु, आत्मा प्रसिद्धः। कर्तृत्वादिविशिष्टरूपेण अहम् इति अनुभवस्तु सर्वेषां वर्तते।
एवञ्च अयं च आत्मा ब्रह्म इति वस्तुस्थितिः, श्रुत्या प्रतिपाद्यमाना वस्तुस्थितिः। सा वस्तुस्थितिर्न ज्ञायतां, तथापि आत्मत्वेन रूपेण सर्वस्य आत्मत्वाच्च प्रसिद्धिः इत्युक्ते आत्मत्वेन रूपेण ब्रह्मणः प्रसिद्धिरस्ति, आत्मत्वेन रूपेण ब्रह्मणः प्रसिद्धिरस्ति। तर्हि पर्याप्तं इति न वक्तव्यम्। आत्मत्वेन रूपेण या प्रसिद्धिः सा इतोपि परीक्षणीया अस्ति। सर्वो हि आत्मत्वेन रूपेण ब्रह्मणः प्रसिद्धिरस्ति इति कथं ज्ञायते? सर्वो हि आत्मा अस्तित्वं प्रत्येति, न नाहमस्मि इति, अहं नास्मि इति न कस्यापि अनुभवः वर्तते। सर्वो हि आत्मनः अस्तित्वमेव सर्वदा प्रमाणं विना एव अवगच्छति। अहमस्मि इति वक्तुं प्रकाशः अपेक्षते इति नास्ति। शरीरं कदाचित् अस्ति वा इति सन्देहो भवति, भवेत् कस्यचित्, परन्तु अहम् इति अनुभवस्तु जाग्रत्काले सर्वदा अस्ति, जाग्रत्काले सर्वदा अस्ति। सन्देहस्तु न जायते तस्मिन् विषये। अनेन किं ज्ञायते? प्रमाणापेक्षा नास्ति इति ज्ञायते। सुषुप्तिकाले अहम् इति स्फुरणाभावेपि आत्मा स्फुरत्येव इति उत्थानानन्तरं स्मरणात् ज्ञायते। एवञ्च सर्वदा आत्मनः भानं तु अस्ति। अहम् इति भानं तु अन्तःकरणसहिततया जाग्रत्काले स्वप्नकाले च भवति, अपेक्षा वर्तते, तावदेव। एवञ्च सर्वो हि आत्मा अस्तित्वं प्रत्येति, न नाहमस्मि, अहमस्मि वा न वा इति सन्देहो वा, नाहमस्मि इति भ्रमो वा कदापि न भवति। अहं ह्यः आसं वा न वा, अहं तत्र गतवान् वा न वा इत्यादि सन्देहो भवति, परन्तु अहमर्थे सन्देहो न अयं। गतवान् वा न वा इति सन्देहो भवति। तस्मिन् कार्यक्रमे मया गतं वा न वा संवत्सरात् पूर्वं कदाचित् सन्देहो भवति, तत् गमनादिविषये सन्देहः, स्वरूपांशे कदापि सन्देहो न भवति तात्पर्यं। यदि हि न आत्मास्तित्वप्रसिद्धिः स्यात्, सर्वो लोकः नाहमस्मि इति प्रतीयात्, आत्मनः अस्तित्वप्रसिद्धिः यदि न स्यात्, आत्मा यदि स्वप्रकाशः सर्वदा न भासेत, तर्हि कदाचित् नाहमस्मि इति कस्यचित् अनुभवः स्यात्। अस्ति वा तथा? कदाचित् आलोचयतु। नाहमस्मि इति प्रतीयात्। आत्मा च ब्रह्म, श्रुत्युक्त वस्तुतः वस्तुगत्या आत्मा ब्रह्म इति, आत्मा च ब्रह्म। इदानीं तदुपरि प्रश्नः क्रियते। यदि आत्मत्वेन रूपेण ब्रह्मणः प्रसिद्धिरस्ति, तर्हि निर्णीतमेव ब्रह्म आत्मब्रह्मणोरैक्यम्। आत्मत्वेन रूपेण ब्रह्मणः प्रसिद्धिरस्ति, आत्मैव ब्रह्म इत्युक्ते आत्मनः प्रसिद्धिरस्ति लोके, जातं खलु? आत्मनः प्रसिद्धिरस्ति। अयमेव आत्मा ब्रह्म इति श्रुत्या उच्यते, तर्हि ब्रह्मणः अपि प्रसिद्धत्वात् इतः परं जिज्ञासा नापेक्षते इति शङ्का। यदि तर्हि लोके ब्रह्म आत्मत्वेन प्रसिद्धमस्ति, ततः ज्ञातमेव इति अजिज्ञास्यत्वं पुनरापन्नं। जिज्ञास्यत्वं नास्ति, किमर्थं जिज्ञासा क्रियते इति न तद्विशेषं प्रति विप्रतिपत्तेः। आत्मा अहम् इति कर्तृत्वभोक्तृत्वादिविशिष्टः कश्चित् पदार्थः लोके प्रसिद्धः तावदेव। तद्विशेषं प्रति विप्रतिपत्तिरस्ति। तद् जीवाभिन्नं वा न वा इति विषये विप्रतिपत्तिरस्ति। अस्याः विप्रतिपत्तेरपि कारणं किम् इत्युक्ते, कर्तृत्वादिविशिष्टरूपेण प्रतीयमानस्य अस्य वस्तुतस्वरूपं किम् इत्यत्रापि विप्रतिपत्तिरस्ति। अहम् इति प्रतीयमानः यः आत्मा, प्रतीयमानः यः पदार्थः, सः यथा प्रतीयते तथैव इति केनापि दार्शनिकेन न स्वीकृतं, ज्ञातव्यं केनापि। अतएव भामतीकारे किमुक्तं, किम् आत्मा निर्गुणपदार्थः,
शुद्धः ब्रह्माभिन्नः इत्येवं वेदान्तेन यदा उपदिश्यते प्रत्यक्षविरोधादेव तद् उपेक्षणीयं भवति इति केनापि न वक्तव्यमिति। प्रत्यक्षविरोधादेव उपेक्षणीयं तत् इति केनापि न वक्तव्यं। कुतः इत्युक्ते अहम् इति अनुभूयमानं प्रत्यक्षं तथैव स्वीकर्तव्यम् इति केनापि वक्तुं न शक्यते। इदं प्रत्यक्षं कदाचित् सर्वैरपि उपेक्ष्यते एव। अहङ्कर्ता इति प्रत्यक्षं भवता स्वीक्रियते, कर्तृत्वविशिष्टः आत्मा इति भवता अङ्गीक्रियते चेत् अहं स्थूलः इति स्वीकर्तव्यम्। अहं स्थूलः इति तु न स्वीक्रियते, तत् कथम्? यतः स्थौल्यम् आत्मनः अस्ति इति कोऽपि नाङ्गीकरोति किल। स्थौल्यम् आत्मनः अस्ति इति नाङ्गीकरोति। शरीरधर्माः अपि प्रतीयन्ते, गच्छामि इति प्रतीयते, गमनादिकं प्रतीयते, एतत् सर्वं केनापि न स्वीक्रियते। तर्हि तदपि प्रत्यक्षमेव। यदि अहम् इति यद्यत् प्रत्यक्षं सर्वं भवता स्वीक्रियते चेत् कोऽपि निर्णयः न कर्तुं शक्यते। तस्मात् प्रत्यक्षे बहु न अभिनिवेष्टव्यं, तत्र आग्रहः न कर्तव्यः इति भामतीकारैरुक्तम्। अतः अहम् इति अनुभूयमानं स्वरूपं तथैव स्वीकर्तव्यं, तदेव आत्मतत्त्वम् इति केनापि नोच्यते, केनापि वादिना। इदं प्रत्यक्षं त्यक्त्वैव किञ्चित् अन्यत् तत्त्वं कल्पितं। क्षणिकविज्ञानमात्मा इति बौद्धेन कल्पितं। कर्तृत्वादिविशिष्टः न तु स्थूलत्वादिविशिष्टः इति नैयायिकैः अङ्गीकृतं। कर्तृत्वादिविशिष्टः इति तु अङ्गीकृतं, स्थूलत्वादिविशिष्टस्तु न। तर्हि इदं प्रत्यक्षम् अहमर्थावगाहि सर्वं प्रत्यक्षं न परिगण्यते भवता। अहमर्थावगाहि प्रत्यक्षं किञ्चित् प्रत्यक्षं परिगण्यते। अस्य किं कारणम् इत्येव। एवञ्च प्रत्यक्षस्य सर्वात्मना स्थानं दातुं केनापि न शक्यते इत्येव। एवञ्च तत्र आत्मनः स्वरूपं बहुविधम् अनुभूयते लोके। तत्र किं तत् वस्तुगत्या निर्णेतव्यम् इत्यस्मिन् विषये प्रथमतः विप्रतिपत्तिरस्ति। वादिनां दार्शनिकानां मध्ये महती विप्रतिपत्तिरस्ति। जीवब्रह्म ऐक्यविषयेपि विप्रतिपत्तिरस्ति। जीवब्रह्म ऐक्यविषये कुतः विप्रतिपत्तिः इत्युक्ते प्रथमतः आत्मनः स्वरूपं किमिति निर्णेतव्यं खलु। ईश्वरस्यापि स्वरूपं किमिति निर्णेतव्यम्। ईश्वरस्य स्वरूपं किम् एकविधं स्वीकृतं वा सर्वैः वादिभिः? नास्ति वा? ईश्वर एव नास्ति इत्यपि केचित् स्वीकृतवन्तः। आस्तिकेष्वपि साङ्ख्यादयः ईश्वरं नाङ्गीकृतवन्तः। तर्हि जीवब्रह्म ऐक्यविषये विप्रतिपत्तिर् ब्रह्माभिन्नजीवस्वरूपं विषये विप्रतिपत्तिरस्ति। ब्रह्मशब्देन किं जीवेष्वेव कश्चित् स्वीकर्तव्यः इति साङ्ख्यमतं। वेदस्य प्रामाण्यं स्वीकुर्वन्ति तर्हि ब्रह्म इति कः उच्यते? जीवेषु मध्ये योगादि अनुष्ठानेन प्राप्तमाहात्म्यः उत्कृष्टशक्तिमान् योगी इत्युक्ते सामान्ययोगी इति मास्तु। सामान्ययोगी इति न नाम हिरण्यगर्भसदृशः, तथा हिरण्यगर्भः सोऽपि योगी इत्युक्ते किं? केनचित् साधनाविशेषेण योगी इत्युक्ते पातञ्जलशास्त्रे विद्यमानं साधनमनुष्ठाय इत्येव न, उपासनादिमाहात्म्येन येन केनापि शास्त्रीयेण मार्गेण विभूतिं प्राप्तः कश्चित्, तस्य जगति कश्चित् व्यापारः भवति तादृशः निग्रहानुग्रहशक्तिमान् संसारान्तर्गत एव जीवविशेषः कश्चित् स्वीकर्तव्यः इति साङ्ख्यानां मतम्। अन्यः मास्तु इति, परमेश्वरः इति नास्ति इति। एवञ्च परमेश्वरस्वरूपविषये जीवस्वरूपविषयेपि विप्रतिपत्तिरस्ति। तर्हि अवश्यम् ऐक्यविषये विप्रतिपत्तिस्तु भवत्येव। तस्मात् तद्विशेषं प्रति विप्रतिपत्तेः इति। अतः किं भवति? विप्रतिपत्तिजन्यसंशयः जायते। वादिप्रतिवादिनोः विप्रतिपत्त्या संशयो जायते। विप्रतिपत्तिजन्यसंशयस्य विचाराङ्गत्वात्
मध्यस्थेन आदौ विप्रतिपत्तिप्रदर्शनीया इति अद्वैतसिद्धौ अस्ति किल तर्हि आदौ विप्रतिपत्तिर्जायते इति कृत्वा तत्परिहाराय संशयो जायते तत्परिहाराय अवश्यं विचारस्तु कर्तव्य एव विचारं विना किमपि निर्णेतुं न शक्यते का अत्र विप्रतिपत्तिरस्ति इत्युक्ते विप्रतिपत्तिं साक्षात् न प्रदर्शयति भाष्यकारः परन्तु भिन्नान् पक्षान् प्रदर्शयति देहमात्रं चैतन्यविशिष्टमात्मा इति प्राकृताः जनाः लौकायतिकाश्च प्रतिपन्नाः लोकायतिकाः लौकायतिकाः द्विधा प्रयोगः अस्ति स्वार्थे अण्णुवा श्यञ्वा न आदिवृद्धिरस्ति चेत् श्यञ् नास्ति चेत् अण् इत्येव अस्तु नास्ति सान्य मास्तु तत्र मम सम्बन्धः नास्ति देहमात्रं चैतन्यमात्मा इति प्राकृताः जनाः लौकाः इदानीम् अन्नुवा शञ्युवा इति विचार देहमात्रं चैतन्यविशिष्टम् आत्मा इति प्राकृताः जनाः लौकायतिकाश्च प्रतिपन्नाः चार्वाकाः एवं स्वीकुर्वन्ति चैतन्यविशिष्टं देहः चैतन्यविशिष्टः देहः चैतन्यं नाम ज्ञानं ज्ञानविशिष्टः देहः आत्मा किमर्थं ज्ञानविशिष्टः इति शवशरीरस्य आत्मत्वव्यावर्तनाय मृतस्य न चैतन्यं मृतस्य देहस्य न चैतन्यम् इति कृत्वा चैतन्यं नाम ज्ञानविशिष्टः आत्मा ज्ञानविशिष्टं शरीरम् आत्मा इति चार्वाकाः वदन्ति तर्हि देहे नाम ज्ञानं नष्टं यदा तदा आत्मा नष्टः इत्येव यतः देहनाश एव आत्मनाशः इति न देह एव आत्मा इत्युक्ते देहनाशः मरणम् इति स्यात् देहनाशस्तु भस्मीभवति यदा तदा एव खलु देहनाशः परन्तु मरणव्यवहारस्तु चैतन्यनाशेन दृश्यते चैतन्यविशिष्टस्य देहस्य नाशः चैतन्यनाशेन भवति किं ज्ञानमिद किञ्चित् ज्ञानमस्ति सुषुप्तौ अपि किञ्चित् ज्ञानमस्ति इति स्वीक्रियते सुषुप्तौ अपि किञ्चित् ज्ञानमस्ति एवं किञ्चित् सूक्ष्मरूपेण ज्ञानम् अस्ति इति सः स्वीकरोति अस्माकमपि अस्ति खलु स्वरूपज्ञानम् अस्ति इति उच्यते देहमात्रं चैतन्यविशिष्टम् आत्मा इति प्राकृताः जनाः लौकायतिकाश्च प्रतिपन्नाः इन्द्रियाण्येव चेतनानि आत्मा इत्यपरे एवं लोकायतिकानां मध्ये एव चार्वाकाणां मध्ये अनेके प्रकाराः देह एव आत्मा इति केचन इन्द्रियाण्यात्मा इति इतोपि किञ्चित् सूक्ष्मबुद्धयः वदन्ति इन्द्रियाण्यात्मा इन्द्रियाणि चेतनान्यात्मा इत्यपरे मन इत्यन्ये विज्ञानमात्रं क्षणिकम् इत्येके बौद्धाः क्षणिकं विज्ञानं तत्र सर्वैरपि किं चिन्त्यते यस्मिन् सति इदं दृश्यं सर्वं प्रकाशते सः आत्मा इत्येव यस्मिन् सति इदमेव सूत्रवाक्यं यस्मिन् सति इदं सर्वं दृश्यं प्रकाशते सः आत्मा इत्येव ज्ञानविशिष्टः देहः वर्तते चेत् इदं सर्वम् अस्माभिः अनुभूयते तर्हि ज्ञानविशिष्टः देहः आत्मा देहस्य ज्ञानविशिष्टः देहः यदा न भवति तदानीमपि इन्द्रियाणि न ज्ञानविशिष्टस्य देहस्य सत्त्वेपि इन्द्रियाणि यदा न कार्यं न कुर्वन्ति
तदा न ज्ञायते, इदं सर्वं बाह्यं न ज्ञायते, तस्मात् इन्द्रियाण्यात्मा इति। परन्तु इन्द्रियाणाम् अभावेपि मनः वर्तते चेत् पर्याप्तम्। इतोपि सूक्ष्मम् आलोचयन्ति। न भवति, इन्द्रियाणाम् अभावेपि मनो वर्तते चेत्, इन्द्रियाणाम् अभावे नाम इन्द्रियाणां व्यापाराभावेपि मनोमात्रं यदि व्यापारवद् भवति तर्हि किञ्चित् प्रतीयते लोके, दृश्यते इत्युक्ते किञ्चित् अनुभूयते। तर्हि अस्माकम् अनुभवस्तु यद्वशात् भवति सः आत्मा, लोकानुभवः यद्वशात् भवति सः आत्मा, मन एव आत्मा इत्यन्ये। अन्ये किं वदन्ति, एतत् सर्वं ज्ञानस्य उपायभूताः पदार्थाः, ते करणभूताः, तेषाम् आत्मत्वं किमर्थं वक्तव्यं? ज्ञानमेव आत्मा इत्यस्तु, ज्ञानमेव आत्मा इत्यस्तु। परन्तु ज्ञानं क्षणिकमेव, स्थिरं ज्ञानं वर्तते इत्यत्र मानं नास्ति। अस्माकं ज्ञानानि उत्पद्य विनश्यमानानि भवन्ति, विनश्यन्ति भवन्ति ज्ञानानि, नश्यति, विनश्यमानानि न, विनश्यन्ति भवन्ति ज्ञानानि। तानि ज्ञानान्येव, ज्ञानसमूहः आत्मा। विज्ञानमात्रं क्षणिकमित्येके, शून्यमित्यपरे, तत् पृथगेव निरूपणीयं शून्यमिति। शून्यवादिनः अस्ति देहादिव्यतिरिक्तः संसारी कर्ता भोक्ता इत्यपरे नैयायिकाः। देहादिव्यतिरिक्तः संसारी कर्ता भोक्ता इति अपरे, भोक्तैव केवलं न कर्ता इत्येके के सांख्याः। भोक्ता एव न कर्ता, प्रकृतिकर्त्री। पुरुषस्तु पुष्करपलाशवन् निर्लेपः भोक्ता। भोक्तृत्वं पुरुषस्य इति अवश्यं वक्तव्यम् इति किमर्थं सः स्वीकरोति ज्ञायते वा? भोक्तृत्वं नाम ज्ञानविशेषः, वृत्तिप्रतिफलितचैतन्यं भोगः। चैतन्यं पुरुषः खलु, पुरुषस्य प्रतिबिम्बः, आत्मनः प्रतिबिम्ब एव, प्रतिबिम्बोऽपि स एव, बिम्बप्रतिबिम्बयोरैक्यात् इति कृत्वा तत् प्रतिबिम्बं पुरुषस्य स्वरूपं, तदेव भोक्तृत्वं। भोक्तृत्वं भोगः इति वक्तव्यं। कथञ्चित् भोगवत्वम् इति, भोगवत्वप्रतीतिस्तु प्रकृतिसम्बन्धात् जायते इति एवं कथञ्चित् निरूपयन्ति। तस्मात् भोक्तृत्वं पुरुषस्य इति वक्तव्यम् इति। किमर्थं नाम, यदि भोक्तृत्वमपि प्रकृतेः स्यात् तर्हि पुरुषः न सिद्ध्यति। सङ्घातपरार्थत्वन्यायेन पुरुषस्य सिद्धिर्वक्तव्या। सर्वोऽपि सङ्घातः परार्थः, संहतः सर्वोऽपि पदार्थः जडं, सर्वं परस्य कृते भवति। सः परः चेतनः पुरुषः आत्मा, पुरुषो नाम आत्मा, आत्मा एवं सिद्ध्यति इति वक्तव्यम्। सङ्घातपरार्थत्वं नाम कोऽर्थः? एवं भोक्तृर्थः इत्यर्थः। सङ्घातः सर्वोऽपि कस्यचित् भोक्तुः सुखदुःखाद्यनुभवाय इति वक्तव्यं। सर्वोऽपि जडपदार्थः कस्यचित् जीवस्य सुखाय वा दुःखाय वा भवति, अन्यथा कश्चित् जडपदार्थः नास्त्येव इति न्यायः लोके अस्ति, एवं लोके दृश्यते। तर्हि अयं भोक्ता अन्यः अपेक्षते खलु। यदि भोक्ता अपि प्रकृतिः एव, भोक्त्री, प्रकृतिरेव यदि भोक्त्री स्यात् तर्हि पुरुषः न सिद्ध्यति, असंहतः सः अन्यः अपेक्षते इति लोके दृश्यते। तस्मात् आत्मा अन्यः सिद्ध्यति, तस्मात् आत्मन एव भोक्तृत्वम् इति वक्तव्यम् इति। कर्तृत्वं तस्य नास्ति, कर्तृत्वं कृतिमत्वं। कर्तृत्वं नाम कृतिमत्वं। कृतिस्तु प्रकृतेर्विकारः, अन्तःकरणस्य विकारः, अन्तःकरणं प्रकृतेर्विकारः, मूलप्रकृतेर्विकारः इत्येवं रीत्या प्रकृतिकर्त्री इति वक्तव्यम्। अस्ति च तद्व्यतिरिक्तः ईश्वरः सर्वज्ञः सर्वशक्तिरिति केचित्। अत्र कः क्लेशः? इदानीं जीवात्मविषये विप्रतिपत्तिर्वा ईश्वरविषये विप्रतिपत्तिर्वा इति भवति सन्देहः। एतावत्पर्यन्तं जीवात्मविषये मतभेदाः उक्ताः।
तद् गोष्ठ्याम् अन्ते किमुच्यते अस्ति तद्व्यतिरिक्तः ईश्वरः सर्वज्ञः सर्वशक्तिरिति केचित् एतत् ईश्वरः तद्व्यतिरिक्तः कश्चन अस्ति अस्यां विप्रतिपत्तौ किमर्थं योजनीयम् इदानीं विप्रतिपत्तिः प्रदर्शिता वा न वा इत्युक्ते प्रदर्शिता आत्मविषये अनेके पक्षाः उक्ताः तर्हि एकैकं योजयित्वा विप्रतिपत्तयः अस्माभिः वक्तुं शक्यन्ते देह एव आत्मा उत न देह एव आत्मा अथवा तद्व्यतिरिक्तः इन्द्रियाण्येव आत्मा अथवा तद्व्यतिरिक्तः अथवा देह एव आत्मा उत इन्द्रियाण्य आत्मा इन्द्रियाण्य आत्मा उत मनः आत्मा सर्वत्र विप्रतिपत्तयः वक्तुं शक्यन्ते विप्रतिपत्तिस्तु सर्वदा एकधर्मिका भवेत् खलु इदानीं किम् अन्ततो गत्वा किम् उच्यते अस्ति तद्व्यतिरिक्तः ईश्वरः इति ईश्वरविषये एतावता नोक्तम् इदानीम् ईश्वरः अस्ति वा न वा इति विप्रतिपत्तिर्वा जीवात्मा किं स्वरूपः देहो वा अतिरिक्तो वा इति विप्रतिपत्तिर्वा इत्युक्ते सर्वाः अपि विप्रतिपत्तयः अत्र अपेक्ष्यन्ते ईश्वरविषये किमर्थं विप्रतिपत्तिः इदानीम् उक्ता इत्युक्ते जीवाभिन्नं ब्रह्म अस्य शास्त्रस्य विषयः इति अपेक्षते जीवाभिन्नः ईश्वरः जीवेश्वर ऐक्यम् अस्य शास्त्रस्य विषयः इति अपेक्षते तर्हि एतदर्थम् ईश्वरस्वरूपमपि परीक्षणीयं केवलं जीवस्वरूपपरीक्षामात्रेण शास्त्रस्य कार्यं न सिद्ध्यति जीवः यथा योगशास्त्रे जीवः शुद्धः व्यवस्थापितश्चेत् पर्याप्तम् एवं न ईश्वरस्य स्वरूपमपि अस्माभिः परीक्षणीयमस्ति जीवाभिन्नं ब्रह्म तत्त्वमसि वाक्यार्थो निरूपणीयश्चेत् ईश्वरस्वरूपं परीक्षणीयं जीवस्वरूपं परीक्षणीयम् उभयोरपि वास्तविकं स्वरूपम् एकमेव इति निर्णेतव्यं पश्चात् तदर्थं व्यावहारिकं स्वरूपं परीक्षणीयं तदर्थं व्यावहारिकं स्वरूपम् आदाय विप्रतिपत्तिः प्रदर्श्यते अस्ति तद्व्यतिरिक्तः ईश्वरः सर्वज्ञः सर्वशक्तिः इति केचित् आं शक्यते वैशेषिकाणां नैयायिकानां योगिनां च मतं भवति अस्ति तद्व्यतिरिक्तः सर्वज्ञः सर्वशक्तिः ईश्वरः इति योगशास्त्रे अङ्गीक्रियते तार्किकैरपि अङ्गीक्रियते इदं किम् अस्माभिर्नाङ्गीक्रियते वा अयं तर्हि अग्रे आत्मा स भोक्तुरित्यपरे एते के आत्मा सः इत्युक्ते सः ईश्वरः अस्य वाक्यस्य योजनं सः ईश्वरः इत्युक्ते यः पूर्वम् उक्तः सर्वज्ञः सर्वशक्तिः यः ईश्वरः उक्तः सः भोक्तुः आत्मा एव इति अपरे वयमेव इति न न न अस्माकं स्वपक्षः एवम् अत्र मतभेदोपि नास्ति वामधिकाराणां तेषाम् एतेषाम् इत्यादि मतभेदो नास्ति अयं स्वपक्षः अपरे इति निर्दिष्टम् अपरे इति इदानीं विप्रतिपत्तिकाले अस्माकं पक्षः इति प्रतिज्ञा मास्तु प्रतिज्ञा पश्चात् क्रियते इदानीं प्रतिज्ञा नास्ति केचित् इति रीत्या उक्तवन्तः परन्तु अयं स्वपक्षः ब्रह्मविद्याभरणकारैः किं कृतम् इत्युक्ते अपरे इत्यस्य न परे वयमेव इत्यर्थः इति वर्णितं परे न वयमेव वयं किं वदामः इत्युक्ते सः यः भवता सर्वज्ञः सर्वशक्तिः इत्युक्तं स एव भोक्तुः अस्य जीवस्य आत्मा स्वरूपम् इत्यर्थः भोक्तुः इत्युक्ते जीवस्य इत्यर्थः संसारे सुखदुःखादिकम् अनुभवन् यः जीवः तस्य आत्मा इत्यस्य स्वरूपम् इत्यर्थः स्वरूपपरः आत्मशब्दः प्रसिद्धः तर्हि यः ईश्वरः सः जीवस्य स्वरूपं जीवेश्वरयोः ऐक्यमेव इति वयं ब्रूमः इति एवं बहवो विप्रतिपन्नाः युक्ति वाक्य तदाभास समाश्रयाः सन्तः अतः सर्वेपि एवमेव वदन्ति इति न तत्र स्वपक्षे युक्तिं वदन्ति वाक्यानि प्रदर्शयन्ति
काश्चन युक्तयः समीचीनाः भवन्ति, काश्चन युक्तयः युक्ति आभासाः भवन्ति। एवञ्च युक्तिं वाक्यं युक्त्याभासं वाक्याभासं सर्वम् आश्रित्य एवं तदीयान् पक्षान् योजयन्ति। तत्र अविचार्य यत्किञ्चित् प्रतिपद्यमानः निःश्रेयसात् प्रतिहन्येत अनर्थञ्च इयात्। निःश्रेयसात् प्रतिहन्येत, निःश्रेयसं मोक्षः। यत्किञ्चित् भवतु, किमर्थं वादविवादः, अस्माकं वादविवादे तात्पर्यम् इच्छा नास्ति, यत्किञ्चित् भवतु इति एवं रूपेण कश्चित् मोक्षमार्गः नास्ति। तत्त्वं निर्धारणीयमेव, तदर्थम् अपेक्षितः वादविवादस्तु कर्तव्य एव। अविचार्य यत्किञ्चित् भवतु, अस्माकं किमर्थं बुद्धेः मर्दनं किमर्थम् इति सम्प्रदायः, कश्चित् सम्प्रदायः न अङ्गीक्रियते। अतः बुद्ध्या यावत् निर्णेतुं शक्यते परोक्षप्रमाणैः, प्रमाणपरीक्षया यावत् निर्णेतुं शक्यते तावत् निर्णेतव्यमेव। यावन्न सम्यक् पूर्णं निर्णेतुं शक्यते, साक्षात्काराय अग्रे यत्नः स्वयं पुनः कर्तव्यः। युक्त्या निर्णयमात्रेण साक्षात्कारो भवति इति न, साक्षात्काराय अन्या अपि सामग्री अपेक्षते। तावता युक्त्या निर्णयो न कर्तव्यः इति न, प्रमाणमादाय निर्णयः कर्तव्यः। अविचार्य यत्किञ्चित् प्रतिपद्यमानः निःश्रेयसात् प्रतिहन्येत अनर्थञ्च इयात्, अनर्थञ्च इयात् प्राप्नुयात्, गच्छेत्। तस्मात् किं कर्तव्यं? वेदान्तवाक्यमीमांसा कर्तव्या। कुतः? वेदान्तवाक्यान्येव आत्मस्वरूपे, जीवात्मस्वरूपे, ईश्वरात्मस्वरूपे तयोरैक्ये च प्रमाणं भवति इति कृत्वा वेदान्तवाक्यमीमांसा कर्तव्या। कथं कर्तव्या? तद् अविरोधितर्कोपकरणा। वेदान्तवाक्यानां तात्पर्यनिर्णयाय उपयुज्यमानाः ये तर्काः, ते सर्वे तर्काः अत्र सङ्गृहीताः वर्तन्ते। तत्र जैमिनीयतर्कः नोपयुज्यते इत्यपि न। अत एव जैमिनीयमीमांसा पठनीया। तत्र अथशब्दार्थः इति तथा अधिकारिलक्षणम् इति न स्थापनीयं। जैमिनीययुक्तयः अवश्यम् अपेक्ष्यन्ते, परन्तु अपेक्षिताः अनेकाः युक्तयः अत्र अपेक्षिताः युक्तयः बादरायणेन सङ्गृहीताः, जैमिनीयशास्त्रादपि सङ्गृहीताः। सर्वेभ्यः शास्त्रेभ्यः, न्यायादिशास्त्रेभ्योऽपि अत्र अपेक्षिताः युक्तयः सङ्गृहीताः वेदान्तवाक्यानां निर्णयाय। तर्हि तानि शास्त्राणि न अध्येतव्यानि इत्येव। अस्तु, परन्तु तदा विशिष्य तत्तच्छास्त्राणां तत्रैव गत्वा ग्रन्थानाम् अध्ययने तु व्युत्पत्तिविशेषस्तु भवत्येव इति कृत्वा तेषामपि शास्त्राणां प्रागेव अध्ययनं कृत्वा इदं पठ्यते चेत् तद् उचितम् इत्यत्र सन्देहो नास्ति। व्युत्पत्तिविशेषो भवति, निरूपणे कौशलं भवति इत्यादिकम् अनुभवसिद्धम् इति। वेदान्तवाक्यमीमांसा तद् अविरोधितर्कोपकरणा। अविरोधितर्कः उपकरणम् उपकारकं यस्याः सा। विरोधिनः अपि तर्काः सन्ति, ते तर्काः न कर्तव्याः इत्यपि अस्ति। तेषां तैः तर्कैः निर्णयो न कर्तव्यः। वेदान्तवाक्यमीमांसा तद् अविरोधितर्कोपकरणा। किं भाष्यकारी तत्र उपदेशपञ्चके श्रुतिमतस्तर्को दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम् इत्यस्ति। तर्हि द्वेधा तर्कः वर्तते इति ज्ञायते। दुस्तर्कः यः श्रुत्यर्थनिर्णय अनुपयोगी तर्कः, तेभ्यस्तर्केभ्यः विरम्यतां। श्रुतिमतः तर्कः, श्रुतिसम्मतस्तर्कः। श्रुतिसम्मतत्वं तु श्रुत्यनुग्राहकत्वं। श्रुत्यनुग्राहकेषु तर्केषु प्रवर्तताम् इत्यपि तैरेव उक्तं। तदविरोधितर्कोपकरणा निःश्रेयसप्रयोजना प्रस्तूयते। ब्रह्मजिज्ञासोपन्यासमुखेन सा किं वेदान्तवाक्यमीमांसा अस्मिन् ग्रन्थे ब्रह्मविचाराय उपयुक्ता या वाक्यमीमांसा। ब्रह्मविचारस्तु अनया अस्यां मीमांसायां व्युत्पत्तिं सम्पाद्य ब्रह्मविचारः कर्तव्यः इति
ब्रह्मविचारोपयोगिनी वाक्यमीमांसा इदानीम् अस्मिन् ग्रन्थे प्रस्तूयते इति अभिप्रायः। ब्रह्मविचारोपयोगिनी वाक्यमीमांसा। मीमांसा नाम तर्क एव इत्युक्तं भामतीकारैः। मीमांसा इति तर्क एव, अयं तर्कः। वाक्यतात्पर्यनिर्णयानुकूलतर्काः, वाक्यतात्पर्यनिर्णयानुकूलानां तर्काणां मीमांसा इति नाम इत्यपि तैः उक्तं। प्रस्तूयते। युक्तिः विचारस्य अङ्गं भवति, तावदेव। न्यायः, युक्तिरेव न्यायः, तर्कः। तदेव तदेव तर्कः इत्यपि वर्तते, विचारः इत्यपि ईषत् वैलक्षण्येन मीमांसापदार्थनिर्वचनमस्ति इति। तस्य उपस्थापनं विचारः। तर्कस्य युक्तेर्वा उपस्थापनं क्रियते खलु परं प्रति वा स्वस्यैव कृते पक्षान्तरनिरासाय वा स्वस्यैव कश्चित् सन्देहो जातः, तस्य सन्देहस्य निवृत्त्यर्थं स्वयमेव कश्चित् तर्कः अनुसन्धीयते खलु। ओ तथा न स्यात्, एवं स्यात् इत्यादिकं तस्य उपस्थापनम् अथवा अनुसन्धानं इति मीमांसा प्रस्तूयते इति जातं वा। व्याकरणविचारः, व्याकरणशास्त्रीयतर्काः अपि कदाचित् अत्र वाक्यतात्पर्यनिर्णयाय अपेक्ष्यन्ते। व्याकरणम् उपेक्ष्यते इति न, व्याकरणशास्त्रीयाः निर्णयाः वाक्यतात्पर्यनिर्णयाय अपेक्ष्यन्ते। यत्र उपयुज्यते तत्र अवश्यं तत् स्वीक्रियते एव। इदानीं ब्रह्मशब्दस्यैव व्युत्पत्तिलभ्यः अर्थः ग्राह्यः। यदा व्युत्पत्तिलभ्यः अर्थः ग्राह्यो भवति, व्युत्पत्तिः अवश्यम् अवगन्तव्या। मयट् प्रत्ययस्य विचारः क्रियते। एवं मयट् प्रत्ययस्य विचारः आनन्दमयः इत्यत्र विकारार्थे मयड् वा प्राचुर्यार्थे वा इत्यादि विचारः बहुत्र क्रियते, बहुत्र अधिकरणेषु आयाति। जातं वा व्याकरणविचारोपि जातः। किं षञ् प्रत्ययो वा अण् प्रत्ययो किं जातम्? आदिवृद्धिर्न भवति इति। आदिवृद्धिर्भवति भवति तद्धितेषु अचामादेः इत्यस्ति। अचो ञिति नित् प्रत्ययः भवति चेत् भवति। परन्तु अन्तिमभागं दृष्ट्वा इदानीं वैयाकरणः इत्युच्यते खलु। वैयाकरणः इत्युक्ते अण् प्रत्ययः। षञ् प्रत्ययो वा अण् प्रत्ययो स्वार्थे भवति। षञ् प्रत्ययश्चेत् इयम् इति आगच्छति। चातुर्वर्ण्यम् इति षण् प्रत्ययः। षञ् अत्र किं जातं? लौकायतिकाः इत्युक्ते अण् प्रत्ययः। षञ् न, अण् प्रत्ययः एव, अनेन उक्तरीत्या अण् प्रत्ययः एव।